there is a problem, please share in the chat. We'll start. Vande tam madavaranendra vadanam madbhagatheyakritiam shundadandasuchalanena jagatam mayantarayamayan vidravya pranati prasanna hridayo yonukta eva swayam rakshatyanvahamatmanoti virudam vaidyesha putrabhidham. Could one of you please confirm if I am audible so that I can be sure and can start? Yes. Thank you. Punah smaranam kurmaha. We'll do it quickly. Ta guhu shri sarvatra guruvarnaha bhavanti. Tataha gau stri ityatrapi gurunyeva madhya monari romrigi iti tatra द्वौ प्रभेदौ स्तः मध्यायां मोनारि सर्वत्र पुनः गुरूणि मृगी इत्यत्र रगणद्वयं सा मृगी लोचना ततः प्रतिष्ठा मुगौ भास्वत्कन्या धन्यायस्याः कूले कृष्णो खेल कन्यायाः उदाहरणं ततः सुप्रतिष्ठायाः किं लक्षणं भवति सुप्रतिष्ठायां पंक्तिः इति वृत्तस्य नाम कृष्णसनाथकर्णकपङ्क्तिः यौनकच्छे चारुचचार ततः गायत्री जातिः तत्र तनुमध्या इति वृत्तस्य नाम मूर्तिपुरशत्रवोरत्यद्भुतरूपा आस्तां मम चित्ते नित्यं तनुमध्या शशिवदनान्यौ शशिवदनानां व्रजतरुणीणाम् अधरसुधोर्मिं मधुरिपुरैच्छत् तः विद्युल्लेखा मोमः गायत्र्यां विद्युल्लेखा तत्र सर्वाणि गुरूणि गोपस्त्रीणां मुख्या विद्युल्लेखा रूपा कालिन्दी तीरे सारे मे श्रीकृष्णेन सौचेद वसुमती राजीवनयना नूनं वसुमती रामा भवति सा नूनं वसुमती सौगः मदलेखा ततः सप्ताक्षरावृत्तिः भवति उष्णिक् तत्र प्रथमं वृत्तं मदलेखा रङ्गे बाहुविरुग्णात् दन्तीन्द्रान् मदलेखा लग्नाभून्मुरशत्रौ कस्तूरी रसचर्चा भौगिति चित्रपदागः ततः अनुष्टुप् जात्यां चित्रपदा इति वृत्तम् यस्य मुखे प्रियवाणी चेतसि सज्जनता च चित्रपदापि च लक्ष्मीस्तं पुरुषं न जहाति ततः विद्युन्माला मोमो गो विद्युन्माला सर्वाणि गुरूणि वासो वल्ली विद्युन्माला बर्हश्रेणी शाक्रश्चापः यस्मिन् सस्तात् तापोच्छित्यै गोमध्यस्थ कृष्णाम्भोधः माणवकं भात्तलगाः माणवकं शतूर्पल्लीर्वत्स माणवकम् नौगौ हंसरुतमेतत् अभ्यागामि शशिलक्ष्मी मञ्जीरक्वणिततुल्यं तीरे राजति नदीनां रम्यं हंसरुतमेतत् ऋजौ समानिका गलौ च यस्य कृष्णपादपद्ममस्ति हृत्तडागसद्म धीः समानिका परेण नुचितत्र मत्सरेण प्रमाणिका प्रमाणिकायाः किम् उदाहरणं गुणाभक्तिरच्युता सदाच्युताङ्घ्रिपद्मयो श्रुतिस्मृतिप्रमाणिका भवाम्बुराशितारिका अतः श्लोकस्य अनुष्टुप् वृत्तस्य सामान्यलक्षणरूपेण श्लोके षष्ठं गुरुज्ञेयं सर्वत्र लघुपञ्चमं द्विचतुष्पादयोर्ह्रस्वं सप्तमं दीर्घं नवाक्षरवृत्तिः
रानसा विहहलमुखी गण्डयोरचय कृशं यन्मुखं प्रक्तदशनम् आयतं कलहनिरतां तं स्त्रियं त्यजहलमुखीं भुजगशिशुभृता नौमः नगणद्वयं ततः एकः मगणः भवति भुजगशिशुभृता वृत्ते किमुदाहरणम् इयमधिकतरं रम्या विकचकुवलय श्यामा भुजगशितानानि सौजौ शुद्धविराटिदं मतं ततः शुद्धविराट् विश्वं तिष्ठति कुक्षिकोटरे वक्त्रे यस्य सरस्वती सदा अस्मद्वंशपितामहो गुरुः ब्रह्मा शुद्धविराट् पुनातुनः अतः पणवनामकम् इति वृत्तम् भक्ता ये शरणमुपागतास्ते अशां नोचिकुरमपि प्रभुः छेत्तुं कोऽपि जगति हे शिवे ते यं कीर्तनः कामनुवाक्यैः शुद्धिः यस्य सदा कंसदृशि भक्तिः राज्यपदे हर्म्यादिरुदारा रुक्मवती विघ्नः खलु तस्य मत्ता ज्ञेया मभसगयुक्ता मत्ता इति वृत्ति पीत्वा मत्ता मधुमधुपाली कालिन्दीये तटवनकुञ्जे उद्दीव्यन्तीर्व्रजजनरामाः कामासक्ता मधुजितिचक्रे नरजगैर्भवेन्मनोरमा मनोरमा इति वृत्तं तरणिजातटे विहारिणी व्रजविलासिनी विलासतः मुररिपोस्तनुः पुनातु वः सुकृतशालिनां मनोरमा त्यौजो गुरुनेयमुपस्थिता एषा जगदेकमनोहरा कन्या कनकोज्ज्वलदीधितिः लक्ष्मीरिव दानवसूदनं पुण्यैर्नरनाथमुपस्थिता ततः इन्द्रवज्रा सुप्रसिद्धं वृत्तं बहूनि उदाहरणानि दृष्टानि अस्माभिः पूर्वस्मिन् वर्गे अस्य वृत्तस्य गोष्ठे गिरिं तस्मात् अहम् इदानीं वयं पुनस्मारणमेव कुर्मः खलु तस्मात् एकमेव उदाहरणं पश्यामः गोष्ठे गिरिं सव्यकरेण धृत्वा दृष्टेन्द्रवज्राहति मुक्तवृष्टौ योगो चक्रेण सुप्रसिद्धं वृत्तम् इत्यतः अस्याः अर्थस्य लक्षणं स्मर्यते चेत् समीचीनं भवति स्यादिन्द्रवज्रा यदि तौ जगौगः सम्यक् स्मृतौ स्थाप्यते चेत् बहु समीचीनं भवति स्यादिन्द्रवज्रा यदि तौ जगौगः ततः उपेन्द्रवज्राजतजास्ततो गौ उपेन्द्रवज्राजतजास्ततो गौ क्षम्यतां so there is so my voice is breaking. I read in the chat but I don't know why it is so because I have a good signal in my modem but maybe because of the rain so I'm sorry it could be because it is pouring down here to fix this. Give me a moment. All right. I am sitting as close to the modem and the signal is good. Okay. So in case, so if anybody is not able to hear, please let me know in the chat box so that I can understand how many are having this problem. Okay, continue. Upendra vajra jatajastato gau jatajaha tataha gau nama jaganaha taganaha jaganaha punaha gurudvayam smaratura
दैवत वैद्य हृद्यत्वदंग संगामृतमात्र साध्यां निवृत्त बाधां कुरुषेण राधाम् उपेन्द्र वज्रादपि दारुणोऽसि उपजातिः अनन्तरोदीरित लक्ष्म भाजौ पादौ यदीयौ उपजातयस्ताः सो उपजातेः उदाहरण रूपेण कुमारसम्भवस्य श्लोकोऽयं दृष्टः प्रत्यर्थिभूतामपि तां समाधे शुश्रूषमाणां गिरिशो मेने विकारहेतौ सति विक्रियन्ते येषां न चेतांसि त एव धीराः सुमुखी दृष्टं वा न स्मर्यते अत्रतः वयम् अद्य पठामः सुमुखी इदमपि वृत्तं त्रिष्टुप् जात्यन्तर्गतमेव तस्माद् एकादशाक्षराणि भवन्ति प्रतिपादं न जलैर्गदिता सुमुखी न जलैर्गदिता सुमुखी न जलैः गदिता सुमुखी सुमुखी वृत्ते वर्णानां क्रमः कथं भवति नगणः भवति प्रथमं नगणः आयाति नगणानन्तरम् एकः जगणः ततः अपरः जगणः ततः लैः नाम लघु अक्षरद्वयं भवति पादस्य अन्ते अस्मिन् वृत्ते क्षम्यताम् न जलैर्गदिता सुमुखी जलैः गदिता सुमुखी. There is God here. Let me check the meter again, but anyway, you will see the udaharana for now. Tarani suta tata kunja grihe vadana vidhusmita didhitihi timira mudasya mukham sumukhi harimavalokya chuchumbachiram tarani suta tata kunja grihe तारणी सर्वाणि लघूनि तस्माद् अयं नगणः ततः मध्यगुरुः जगणः आयाति सूतात अत्र जगणः पुनः एकः जगणः मध्यगुरुः टकुञ्ज अत्र जगणः ततः एकः लघुः ततः एकः गुरुः audio is very feeble. I am sorry. Idanim katham asti? How is it now? Is it better now? I have removed my mic and now it's okay. Yes, all fine, better. Samyak asti. Thank you. Astu. तत्र लक्षणे दोषः अस्ति न जलगैर्गदिता सुमुखी इत्येव लक्षणं
So najajalagai. So najajalaga. So that is the krama. टङ्कने दोषः कृतः मया क्षम्यतां तरणि सुतात तटकुञ्जगृहे तरणि नगणः सुतात जगणः पुनः एकः जगणः टकुञ्ज जगणः गृ एकः लघुः ततः गुरुः नजजलगैः गदिता सुमुखी श्लोकस्य कः अर्थः तरणिसुता तट अस्माभिः बहुत्र दृष्टः तरणिसुता नाम यमुना तरणिः सूर्यः तस्य सुता यमुना यमुनायाः तटे कुञ्जगृहे वदनविधुस्मितदीधितिभिः तिमिरम् उदस्य वदनविधुः विधुः नाम चन्द्रः वदनमेव विधुः वदनविधुः तस्य स्मितं स्मितं नाम मन्दहासः वदनविधुस्मितदीधितिभिः दीधितिः नाम कान्तिः वदनविधुस्मितदीधितिभिः तिमिरम् उदस्य अन्धकारं दूरीकृत्य इति अर्थः दूरीकृत्य सुमुखी काचन सुमुखी गोपी हरिम् अवलोक्य कृष्णम् अवलोक्य तस्य मुखं चुचुम्ब तस्य मुखं चुम्बितवती इति अर्थः सुलभः श्लोकः कस्य उदाहरणं सुमुखी वृत्तस्य उदाहरणं तस्मादेव उदाहरणेपि सुमुखी इति वृत्तस्य नाम समीचीनतया अत्र निविष्टः वर्तते अग्रे सरामः दोधकम् इति अग्रिमवृत्तस्य नाम दोधकवृत्तमिदं भभभाद्गौ इति दोधकस्य लक्षणम् उदाहरणं पश्यामः दोधकमर्थविरोधकमुग्रं स्त्रीचपलं युधिकातरचित्तं स्वार्थपरं मतिहीनममात्यं मुञ्चति यः नृपतिः स सुखी स्यात् दोधकमर्थविरोधकमुग्रं किं लक्षणं भगणत्रयं ततः गुरुद्वयम् इत्येव पादे अस्य वृत्ते क्रमः भवति भगणत्रयम् अपेक्षते पुनः अन्ते गुरुद्वयम् भगणस्य किं लक्षणम् आदिगुरुः भगणः गमध्याद्यौ ज्भौ तत्र गुरुः यदा मध्ये भवति तदा जगणः भवति गुरुः यदा आद्यः भवति तदा भगणः अत्र त्रयः भगणाः दृश्यन्ते दोधक अत्र आदिः गुरुः तस्मादयं भगणः मर्थवि अत्र मकारः यद्यपि ह्रस्वः संयोगपरत्वात् अयं गुरुत्वेन गण्यते तस्मादयमो अयमपि भगणः रोधक अत्रापि आदिः आदिमहावर्णः गुरुः अन्ते गुरुद्वयम् दोधकमर्थविरोधकमुग्रं कः अर्थः श्लोकस्य अमात्यं यः नृपतिः मुञ्चति अमात्यं नाम मन्त्रिणम् अमात्यः नाम मन्त्री मन्त्रिणं यः नृपतिः राजा मुञ्चति त्यजति सः सुखी स्यात् सः सुखी भवति कीदृशं मन्त्रिणं मुञ्चति कीदृशः मन्त्री त्यक्तः भवेत् चेत् राजा सुखी भवति अत्र तादृशस्य लक्षणानि उच्यन्ते दोधकं नाम दोधकः नाम यः तत्र यजमानस्य धनापकारकः सः दोधकः इति उच्यते यः यजमानात् धनम् अपहर्तुं
तत्र अपहर्तुं चिन्तयति सः दोधकः भवति तादृशम् अमात्यम् एवमेव अर्थविरोधकम् अर्थसम्पादने यस्य तत्र अर्थसम्पादने यस्य रुचिः न भवति अथवा अर्थः कथं सम्पादनीयः इति यः न जानाति तादृशः अर्थविरोधकः तम् उग्रं स्त्रीचपलं युधिकातरचित्तं युद्धे यस्य चित्ते तत्र दृढता न भवति परन्तु सः कातरः नाम सः भीरुः भवति युद्धे तस्य युद्धं भवेत् चेत् तत्र तस्य धैर्यहानिः एव जायते न तु सः धैर्यवान् तादृशः युधिकातरचित्तः तं स्वार्थपरं यः स्वार्थपरः वर्तते मतिहीनं यस्य बुद्धिः नास्ति तादृशम् अमात्यं यः नृपतिः मुञ्चति सः सुखी स्यात् इति दोधकवृत्तस्य उदाहरणं दोधकमर्थविरोधकमुग्रं स्त्रीचपलं युधिकातरचित्तं स्वार्थपरं मतिहीनममात्यं मुञ्चति यो नृपतिः स सुखी स्यात्। शालिनी एषा शालिनी प्रसिद्धा वर्तते साहित्ये बहुत्र शालिनी वृत्तस्य उपयोगः कविभिः कृतः वर्तते तस्मात् अस्याः उदाहरणानि वयं पश्यामः द्वित्राणि उदाहरणानि वयं पश्यामः शालिन्युक्तां तौ तगौ गोब्धिलोकैः शालिन्युक्तां तौ तगौ गोब्धिलोकैः एव शालिन्याः लक्षणं कः क्रमः वर्णानां क्रमः अत्र मगणः आद्यः गणः भवति मगणः ततः एकः तगणः पुनः एकः तगणः अन्ते गुरुद्वयम् मगण तगण गुरुद्वयम् इत्येव अस्याः क्रमः प्रतिपादम् एवमेव क्रमः भवति शालिनी वृत्ते गोब्धिलोकैः इत्यनेन तगणः एकः गुरुवर्णः एतद्वयं तगौ इत्यनेन सूच्यते गः इत्यनेन अन्ते विद्यमानः गुरुवर्णः सूच्यते तस्मात् मगण तगणयोः मेलनं तौ इत्यनेन बोध्यते तगौ इति तगणस्य एकस्य गुरुवर्णस्य सूचना दीयते तगौ इत्यनेन अन्ते विद्यमानस्य गुरुवर्णस्य सूचना अनेन पदेन दीयते गो इत्यनेन गः अब्धिलोकैः यतिः भवति कः अर्थः अब्धिः नाम समुद्रः चत्वारः समुद्राः प्रसिद्धाः तस्मात् चतुर्भिः सप्तभिः च विरामः भवति नाम चतुर्णाम् अक्षराणाम् अनन्तरम् एकः लघुविरामः ततः सप्तानाम् अनन्तरम् एकः विरामः नाम चतुर्णाम् इत्यनेन पादमध्ये चतुर्णाम् अक्षराणाम् अनन्तरम् एकः लघुविरामः दीयते ततः ऊर्ध्वं सप्त अक्षराणि गण्यन्ते चेत् पादान्ते वयम् आगच्छामः पुनः पादान्ते एकः विरामः इति विरामद्वयं भवति एकस्मिन् पादे अत्र शालिन्यां कथमिति उदाहरणं दृष्ट्वा पश्यामः मत्ता गोष्ठी गर्भमूढ प्रलापा प्रौढा गाढा लिंगिता यौवनेन मध्वा ताम्रस्वेदमीलत्कपोला लोला लीला शालिनी कस्य नेष्टा। पश्यन्तु लक्षणसमन्वयं कुर्मः तौ इत्युक्तम् मगणः तगणः मत्तागो इत्यत्र सर्वाणि गुरूणि तस्मादयं मगणः ततः ष्ठीगर्भ अन्तलघुः तस्मात् अयं
तगणः पुनः अन्तलघुत्वात् अपरः एकः तगणः पुनः गुरुद्वयम् अन्ते गुरुद्वयं लाप मत्ता गोष्ठी गर्भमूढ प्रलाप प्रौढा गाढालिङ्गिता यौवनेन मध्वा ताम्रस्वेदमीलत्कपोला लोला लीला शालिनी कस्य नेष्टा लोला लोला लीलाशालिनी कस्य नेष्टा भवति लीलाशालिनी नाम प्ले गर्ल इति वक्तुं शक्यते लाइक अ प्ले बॉय यू कैन से लीलाशालिनी somebody a woman who is who is very very good at amorous sports इति वक्तुं शक्यते लोला सा एव लोला लीलाशालिनी कस्य नेष्टा कस्य वा पुरुषस्य इष्टा न भवति पुनः एषा लीलाशालिनी कीदृशी मत्ता मत्ता so matta pramatta nama probably somebody who has yaya madhyapanam kritam tadrishi syat kadachit matta evamev goshthi garbha moodha pralapa so goshthi garbha can be thought of as I was thinking about the artha for this verse so goshthi garbha is probably goshthi is like a club perhaps so you can take it as somebody who is chatting in the middle of a pub or a club okay you have to take it so goshthi garbha moodha pralapa so somebody who is actually chatting her way in the middle of a clubhouse goshthi garbha moodha pralapa praudha gadhalingita yauvanena gadham alingita gadhalingita nama yauvanena samyak alingita nama yuvati या अस्ति यौवन परिपूर्णा या वर्तते तादृशी मधु आताम्र स्वेद मीलत् कपोला तस्याः कपोल प्रदेशः गण्डदेशः कथमस्ति स्वेद मीलत् अस्ति स्वेदेन मीलत् अस्ति स्वेद बिन्दुभिः मीलत् अस्ति मीलत् मीलति नाम so twinkling इत्यर्थः so her cheeks are twinkling with drops of sweat पुनः स्वेद बिन्दूनि आताम्राणि सन्ति madhuni santi madhuni nama soft santi so small soft balls of sweat that are and in a somewhat a crimson color on her kapola tadrishi lola leela shalini kasya va na ishta bhavati iti shalinyaah udaharanam asmabhih समीचीनतया स्मर्तव्यं तु तौ तगौ पुनः एकः गुरुः इत्येव लक्षणं स्मर्तव्यं वयं प्रसिद्धानि पद्यान्यपि सन्ति शालिन्याम् इदं बहु प्रसिद्धं पद्यं शालिन्यामेव वर्तते एकं शास्त्रं देवकी पुत्रगीतम् एको देवो देवकी पुत्र एव एको मन्त्रस्तस्य नामानि यानि कर्माप्येकं तस्य देवस्य सेवा so instead of remembering the previous verse one can remember this it is more easy and popular sulabhamapi ekamev shastram yat devaki putra geetam devaki putrena geetam nama bhagavad gita sa eva एकमेव शास्त्रं तत् गीता ततः एको देवः एकः एव देवः सः देवकी पुत्रः एव कृष्णादन्यः कोऽपि देवः नास्ति एकमेव एको मन्त्रः एकः एव मन्त्रः किं तत् तस्य नामानि तस्य यानि नामानि सन्ति तानि सर्वाण्यपि मन्त्रभूतानि एकमेव कर्म करणीयमपि एकमेव किं करणीयं तस्य देवस्य सेवा करणीया एकं शास्त्रं देवकी पुत्रगीतम् एको देवो देवकी पुत्र एव एको मन्त्रस्तस्य नामानि यानि कर्माप्येकं तस्य देवस्य सेवा अपरमपि उदाहरणं अयमपि श्लोकः बहु प्रसिद्धः नीतिशतके भवति आज्ञापालनं ब्राह्मणानां दानं भोगो मित्रसंरक्षणं च येषामेते षड्गुणान प्रवृत्ता कोऽर्थस्तेषां पार्थिवोपाश्रयेण
पार्थिवोपाश्रयेण कः अर्थः नाम किं प्रयोजनं पार्थिवानाम् आश्रयेण पार्थिवः नाम राजा राज्ञाम् आश्रयेण तेषां समीपं गत्वा तेषां सेवनेन किं वा प्रयोजनं भवेत् कः वा अर्थः भवेत् इति प्रश्नः अन्तिमे पादे कीदृशानां राज्ञां सेवा न कर्तव्या कीदृशानां राज्ञां सेवनेन कोऽपि अर्थलाभः न भवेत् इति चेत् येषाम् एते षड्गुणा न प्रवृत्ताः येषां राज्ञां पूर्वोक्ताः इदानीं प्रथमे द्वितीये च पादे ये गुणाः उच्यन्ते ते गुणाः येषु न वर्तन्ते तादृशां सेवनेन येषाम् एते षड्गुणा न प्रवृत्ताः तेषां पार्थिवानाम् उपाश्रयेण सेवनेन कः वा अर्थः किं वा प्रयोजनम् के ते गुणाः so ajna is like what can I say ajna nama यस्य राज्ञः आज्ञा अथवा कोऽपि आदेशः राज्ञा दीयते चेत् तस्य आज्ञायाः पालनं निश्चयेन भवति तादृशी शक्तिः सर्वैः राजभिः आज्ञा दातुं शक्यते परन्तु तस्य पालनं निश्चयेन भवेत् तत्र तस्याः आज्ञायाः पालनं निश्चयेन भवति इति तत्र नियमः आज्ञां नियामयितुं का शक्तिः अस्ति आज्ञायां राज्ञः आज्ञायां शक्तिः अस्ति चेत् कः अर्थः तत्र only if the words of the king have a power, okay, that is denoted by this ajna, okay, so the words of the king have to have some power. तत्र तेषाम् आज्ञायाः आज्ञानां शक्तिः इत्येव आज्ञा शब्देन उच्यते आज्ञा ततः कीर्तिः they should also have कीर्ति ब्राह्मणानां पालनं महाराजानां मुख्यं कर्तव्यं भवति तदपि गुणरूपेण भवितव्यं ततः दानं भोगः नाम अर्थस्य धर्मानुसारेण उपभोगः अर्थः सर्वेषां राज्ञां भवत्येव परन्तु तेषां समीपे विद्यमानस्य अर्थस्य उपयोगः कथं क्रियते धर्मानुकूलं क्रियते वा अथवा अधर्मकार्येषु तस्य अर्थस्य उपभोगः भोगः नाम उपयोगः क्रियते वा इति द्रष्टव्यं भोगः नाम समीचीनतया धर्मानुकूलेन अर्थस्य भोगः उपयोगः ततः मित्रसंरक्षणं राज्ञां मित्राणि आपदि पतन्ति चेत् सः राजा तेषां रक्षणे तत्परः भवेद्वा न वा तदपि द्रष्टव्यम् एते षड्गुणाः बहु मुख्याः सन्ति येषाम् एते षड्गुणाः न भवन्ति न प्रवृत्ताः तादृशां राज्ञां सेवनेन किमपि प्रयोजनं नास्त्येव इत्येव श्लोकस्यास्य आशयः शालिन्याम् अस्ति प्रसिद्धः नीतिशतकश्लोकः अग्रे सरामः वातोर्मी इति वृत्तस्य नाम वातोर्मीयं क्षम्यतां let us see the yati also here we saw that चतुर्भिः सप्तभिश्च यतिः इति दृष्टः आज्ञाकीर्तिः पालनं ब्राह्मणानां दानं भोगो मित्रसंरक्षणं च येषामेते षड्गुणा न प्रवृत्ता कोऽर्थस्तेषां पार्थिवोपाश्रयेण वातोर्मी इति वृत्तम् वातोर्मीयं कथितां भौतगौगः मगणः भगणः तगणः गुरुः
इति अत्र क्रमः उदाहरणं चतुर्भिः सप्तभिश्च पूर्ववदेव यतिः यात्युत्सेकं सपदि प्राप्य किञ्चित् स्याद्वा यस्याश्चपला चित्तवृत्तिः या दीर्घा सा त्याज्या सा स्त्री द्रुतवातोर्विमाला मगणः प्रथमः गणः मगणः सर्वाणि गुरूणि ततः कंसप आद्यः गुरुः तस्मादयं भगणः कंसप अन्तलघुः तगणः भगणः ततः तगणः दि प्राप्य किञ्चित् यत्र गुरुद्वयम् कः अर्थः श्लोकस्य त्याज्या शास्त्री द्रुतवातोर्मिमाला. So once again about what kind of a stree should not be pursued. Shastri tyajya druta vatormimala. So she is chanchala like the vatormimala. Urmimala is a string of waves on the ocean and she very swift. Okay, Urmimala. That is on the ocean, especially when it is windy. Okay, so and she is tadrishi drutavatormi maleva ya bhavati sa stri tyajya punaha kidrishi yatyutsekam sapadi utsekam yati. So she gets angry very quickly or very arrogant very quickly. Prapyakin, sapadi prapyakinchit. So having obtained something, immediately she can get arrogant once she gets what she wants. Syadva, yasyaha chapala chitta vrittihi, yasyaha chitta vrittihi, mano vrittihi, chapala, sadaiva chanchala asti, ya dirghangi, and sputa shabdattahasa, and one who has a very loud laughter, tyajya sastri druta vatormin. Not a very famous meter. So let us continue. Let us go to Banarasai syad bhatanagai shrihi. Banarasai syad bhatanagai shrihi. Shrihi. I think this has one more name. Yeah, it is also called Mauktika Mala. Mauktika Mala ti asyaha aparam nama. Panchabhihi षड्भिश्च यतिः पञ्चमाक्षरानन्तरं यतिः भवति अस्मिन् वृत्ते पञ्चभिः ततः षड्भिः नाम पादस्य अन्ते बाणरसैः तस्मादेव बाणानि कामस्य पञ्चबाणानि भवन्ति प्रसिद्धानि तस्मादेव बाणशब्देन पञ्चसंख्या गृह्यते ततः षड्रसाः रसैः इत्यनेन षड् इति संख्या गृह्यते बाणरसैः स्यात् भतनगगैः अन्ते गुरुद्वयं गगैः इत्यनेन गुरुद्वयम् उच्यते भगणः तगणः नगणः इत्येव क्रमः उदाहरणं पश्यामः शोभनवर्णा सुविशदजातिः सुक्रमराजद्गुरुलघुयुक्ता सद्यतिरम्या बुधहृति छन्दो मौक्तिकमाला विलसति हृद्या शोभनवर्णा सुविशदजातिः सुक्रमराजद्गुरुलघुयुक्ता सद्यतिरम्या बुधहृदि छन्दो मौक्तिकमाला विलसति हृद्या शोभनवर्णा सुविशदजातिः शोभन आद्य गुरुः भगणः अन्तलघुः तगणः वर्णासु विशद ननः सर्वाणि लघूनि तगणः गुरुत्वे शोभनवर्णा सुविशदजातिः सुक्रमराजद्गुरुलघुयुक्ता सद्यतिरम्या बुधहृदि छन्दो मौक्तिकमाला विलसति बुधहृदि विदुषां हृदये छन्दो मौक्तिकमाला मौक्तिकमाला नाम छन्दः हृदयहारिणी विलसति कीदृशी शोभनवर्णा तत्र वर्णानां क्रमः अस्मिन् वृत्ते बहु शोभनः अस्ति तस्मात् शोभनवर्णा सुविशदजातिः समीचीना जातिः जात्यन्तर्गता
एषा मौक्तिकमाला सुक्रमराजत् गुरुलघुयुक्ता तत्र गुरुलघु अक्षराणां क्रमः सः साधु सुष्ठु वर्तते सुष्ठु क्रमः सुक्रमराजत् गुरुलघु वर्णयुक्ता वर्तते यतिरम्या तत्र यतिबद्धा वर्तते तत्र यतिः अपि रम्या अस्ति अस्मिन् वृत्ते बुधहृदि छन्दो मौक्तिकमाला इति अपरं नाम अस्य वृत्तस्य श्रीः इत्येकं नाम मौक्तिकमाला इत्यपरं नाम तादृशी मौक्तिकमाला हृद्या हृदयहारिणी विलसति सरामः भौन्लौगस्याद्भ्रमरविलसितम् चतुर्भिः सप्तभिश्च यतिः इति सम्प्रदायः अस्मिन् वृत्ते भौन्लौगः मगणः भगणः नगणः एकः लघुः अन्ते गुरुः अनेन भ्रमरविलसितम् इति वृत्तं भवति उदाहरणम् मुग्धेमानं परिहर न चिरात् तारुण्यं ते सफलयतु हरिः फुल्लावल्ली भ्रमरविलसिता भावे शोभां कलयति किमुताम् मुग्धेमानं परिहर न चिरात् मगणः सर्वगुरुः मगणः अन्तलघुः तगणः नं परिहारण नगणः एकः लघुः ततः गुरुः मुग्धे मानं परिहर न चिरात् कः अर्थः गोपीम् उद्दिश्य उच्यते कापि सखी गोपीम् उच्यति मुग्धे हे मुग्धे मानं परिहर न चिरात् सद्यः एव मानं क्रोधं परिहर ते तारुण्यं ते यौवनं तव यौवनं हरिः सफलयतु नाम पूरयतु पूर्णं करोतु इत्यर्थः फुल्लावल्ली भ्रमरविलसिता भावे शोभां कलयति किम् भ्रमरविलसिता फुल्लावल्ली विकसिता वल्ली नाम लता भ्रमरविलसिता भावे नाम कापि वल्ली अस्ति लता अस्ति सा फुल्ला वर्तते फुल्ला नाम तस्यां विद्यमानानि सर्वाण्यपि पुष्पाणि विकसितानि सन्ति यदा पुष्पं विकसितं वर्तते विकसितं पुष्पं दृष्ट्वा कोऽपि भ्रमरः तत्र आगत्य पुष्पे विद्यमानं मधुनः पानं न करोति चेत् पुष्पस्य साफल्यमेव न भवति खलु तथैव फुल्लावल्ली भ्रमरविलसित अभावे अत्र सन्धिः अस्ति भ्रमरविलसिता भावे तां शोभां कलयति किं तां वल्लीं शोभां कलयति किं तस्याः वल्याः शोभा भवेद्वा यदि भ्रमरविलसितं न भवति चेत् सा वल्ली भ्रमरविलसिता न भवेत् चेत् तेन तस्याः शोभा न वर्धते खलु तस्मादेव हे मुग्धे हे गोपी त्वं मानं परिहर त्वं क्रोधं त्यज अचिरादेव कृष्णः तव समीपम् आगत्य तव यौवनं सफलयति इति सखी वदति अत्र भ्रमरविलसिता इति वृत्तस्य नाम अपि आगतम् फुल्लावल्ली भ्रमरविलसिता भावे रथोद्धता अपि प्रसिद्धा एव बहुत्र साहित्ये अस्याः उपयोगः दृश्यते तस्मात् वयम् उदाहरणानि पश्यामः रान्नराविहरथोद्धतालगौ रान्नराविहरथोद्धतालगौ रात न रौ इह रथोद्धता लगौ रः रात तस्मात् रगणः पादे
आयाति, ततः प्रथमं रगणः आयाति, ततः नगणः, ततः पुनः एकः रगणः, रात् नरौ, रगणानन्तरं नगन रगणौ भवतः, अन्ते एकः लघुः गुरुश्च भवतः। इत्येव रथोद्धतायां क्रमः। पादे यतिः, पादान्ते एव यतिः, पादमध्ये अस्मिन् वृत्ते यतिः नास्ति इत्येव नियमः। पश्यामः। सुप्रसिद्धः अयं श्लोकः। मुकुन्दमाला इति अत्र कुलशेखरेण राज्ञा कृता वर्तते एषा कृतिः मुकुन्दमाला इति बहु प्रसिद्धः। तत्र अयं श्लोकः। चिन्तयामि हरिमेव सन्ततं मन्दमन्दहसिताननाम्बुजं नन्दगोपतनयं परात्परं नारदादिमुनिवृन्दवन्दितं। चिन्तयामि हरिमेव सन्ततं, चिन्तया मध्यलघुः रगणः, मिहरि रात् नरौ इत्युक्तम्। तस्मात् रगणानन्तरम् एकः नगणः अपेक्षते, तस्मात् सर्वलघुः नगणः। मेवस पुनः एकः रगणः, ततं लघुः एकः, गुरुः एकः। सन्ततं चिन्तयामि हरिमेव सन्ततं मन्दमन्दहसिताननाम्बुजं नन्दगोपतनयं परात्परं नारदादिमुनिवृन्दवन्दितम्। सुलभः अर्थः। अहं हरिं सन्ततं चिन्तयामि, हरिमेव चिन्तयामि सन्ततं सदैव। कीदृशः सः? मन्दमन्द हसित आनन अम्बुजं, नन्दगोपतनयं, सः नन्दगोपस्य सूनुः, तनयः, परात्परः, नारदादिमुनिवृन्द मुनिगण वन्दितः, तादृशं हरिम् अहं सततं चिन्तयामि। बहु प्रसिद्धम् इदं पद्यम्। यत्र यत्र रघुनाथकीर्तनं तत्र तत्र कृतमस्तकाञ्जलिं बाष्पवारि परिपूर्णलो I think I have mixed up two shlokas. बाष्पवारि परिपूर्णलोचनं मारुतिं नमत राक्षसान्तकं. You can take that or you can take it like this. पारिजाततरुमूलवासिनं आयामि पाननन्दनं. It is there in Rathodhata only. So yatra yatra रघुनाथकीर्तनं, यत्र य मध्य लघुः तस्माद् अयं रगणः, त्रीणि लघूनि तस्माद् अयं रगणः, नाथकी पुनः मध्य लघुः रगणः, ऋत्त लघुः नं गुरुः। सर्वैः ज्ञायते एव इत्यमिदम्। अपरम् उदाहरणं पश्यामः। रघुवंशात् उद्धृतं पद्यं। रघुवंशे कौशिकेन स किल क्षितीश्वरो राममध्वर विघातशान्तये काकपक्षधरमेत्ययाचितस्तेजसां हि समीक्ष्यते। कौशिकेन सः किल क्षितीश्वरः, सः क्षितीश्वरः, सः क्षितीश्वरः नाम भूपतिः, राजा दशरथः रामम् एव अध्वर विघात शान्तये याचितः। कौशिकेन विश्वामित्रेण रामम् अध्वर विघात शान्तये काकपक्षधरम् एत्य याचितः। सः राममेव याचितवान्, न तु अन्यम्। परन्तु रामः तदानीम् ऊनषोडशवर्षीयः आसीत्। सः बालः अथवा कुमारः एव, न तु सः योद्धा। दशरथं रामं तत्र अध्वरघातार्थम्, अध्वतविघातशान्त्यर्थम्, अध्वरः नाम यः, तस्य यज्ञस्य विघातः क्रियमाणः आसीत् राक्षसैः। तस्य शान्त्यर्थम्, अध्वर विघात शान्त्यर्थं यदा सः रामं याचितुं तत्र अयोध्याम् आगतवान् आसीत्, तदा रामः कुमारः। ततः पूर्वं रामेण
कुत्रचित् तत्र युद्धादिकं कृत्वा सः महान् योद्धा महावीरः इति केनापि न ज्ञातमासीत् तदानीमपि विश्वामित्रः तथापि राममेव अध्वरविघातशान्तये याचितः तेजसां हि न वयः समीक्ष्यते तेजसां वयः न समीक्ष्यते सुप्रसिद्धं सुभाषितम् इदं so this is a very famous subhashita so when you are looking for somebody's valor so the age is not a matter at all when you think of when you are seeing the valor so all that matters is what one is capable of dakshata eva drishyate na tu vayah iti raghuvamshad uddhritam okay we can stop here and I will take questions perhaps yes let me stop here sorry so there is one question that says that we have skipped one vritta 23rd vritta I will look into it if I have skipped and if I have skipped something I will come back in the next class slides from the previous lecture I will ask them to upload error in the example of what भ्रमर विलसितम् एवं वा let me see meanwhile please send your questions in the chat box I am just looking at Bhramara Vilasita give me a moment what is the lakshana of Bhramara Vilasita Magana Bhagana Nagana La Lakhu Guru okay Magana Magana Bhagana should be I think I have the color coding is wrong Mahodaya perhaps that is what you're saying because Jairam Mahodaya can you hear me madam. Yeah that is what I'm trying to say the color coding it says yeah I'm sorry I missed the color coding it should have been the pa sa bra all these are lagu yeah I will correct it I will correct the color coding and upload thank you I got one more question madam yes in all these last few ones ante padante yatihi asti iti likhidam kintu padante tu sada yatihi eva bhavati khalu padante sada yatihi bhavati so why do they mention it explicitly I don't understand padante yatihi iti samanya niyama yeah sorry padante so why are they mentioning in these things that padante yatihi bhavati iti in these definitions yeah okay because saptami be I'm sorry okay yeah I don't know I mean why is it specially mentioned I don't know but it is a samanya niyama I mean almost all the padas are all the verses are going to have yati at the end of the pada why is it explicitly mentioned it could have been mentioned as a separate rule yeah maybe I don't know I cannot think of an answer immediately I will maybe ponder over it or is it also to say that we have to like you had mentioned earlier that the ending shabda should always be treated mostly as a guru so we have to yeah but that has got nothing to do with yati right? okay
That has got nothing to do with yati. And I also wanted to mention one more thing regarding yati. So because even in the last class, I think there was a question about yati bhanga. So I was going through the many examples and I was trying to find yati bhanga, and what I understand is this, that yati, when there is a niyama in the verse that at this in this particular after these many aksharas there has to be a pause, the ideal case would be to compose a padya like that. But then in the sahitya we always have numerous exceptions. And now, as the question was in the previous class, if one word can be broken between a pause, right? That was the question. So, if we consider samastapada, Samskrita is going to have very, very long compounds. It is famous for using samastapada. So, it is common that at the end of a pada, you break the samastapada, but you break it at the end of a meaningful portion. In the sense that suppose you're going to use a long compound, say Rama Lakshmana Bharata Shatrugnaha, you're going to say like that. You pause after Rama Lakshmana, or you're going to pause after Rama Lakshmana Bharata, and then take it to the next pada. This way, it is very, very commonly found. But then, do you also break in between, and so that the words itself become meaningless? That is, you pause it at, like, for example, take the famous verse from Niti Shataka, Labheta sikatasu tailamapi yatnataf pidayan. There is one verse like that. Probably we will see it when we see the Prithvi Vritta. This is composed in the Prithvi meter, and the Prithvi meter requires that Labheta sikata sutai. See, after the 8th akshara, you need a yati. That is the niyama of the Prithvi Vritta. But if you take this verse, Labheta sikata sutaila. So the meaningful pause comes after taila, but then the verse is composed such that at tai, there is a break, in the sense that the yati should be after tai, but then if you stop pronouncing, I mean, if you break it there, you're breaking it between a meaningful word. But these cases are very, very rare. And there are poets who have who have composed such works where there is such an unusual yati break. But usually what happens is long compounds, a meaningful portion is cut, and then the compound continues in the next pada. Such a break is very, very commonly found. But ideally, even in a compound word, the compound word is considered as one pada. So you're not actually supposed to break at any portion, but then we find numerous verses where such a usage is there. And also, of course, we have sandhi breaks. Those are very common, but such word breaks are very, very rare. And ideally, they should be avoided. But then some extraordinary poets have made use of such, created padyas with such yati breaks, and mostly that too occurs in longer meters, not in shorter meters. So this is something that it's interesting talking about yati, madam. This in Carnatic music, composers like Muthuswami Dikshidhar, they've used this gopucha yati, that is like a cow's tail. It keeps shrinking, the words. Yeah. So that is also a form of yati, is it? I didn't fully understand. I don't know, but I have heard of this. Like the very famous Sri Varalakshmi Namostute has that. Yes, position, exactly. Right? Rasapade. But I do not know about. I don't know. I don't know how to link that in this. At least now, maybe I have to think. Okay, ma'am. Thank you. Dhanyavada. Shankari Bhagini. Namaste Bhagini. वातोर्मि इति वृत्ते एवं यतिः चतुर्थ अनन्तरं सप्त इति कथं ज्ञायते? सम्प्रदायेनैव ज्ञायते. तत्र लक्षणे न दत्तं वर्तते. लक्षणे नास्ति, परन्तु सम्प्रदाये एवम् अस्ति इति मयापि टीका एव दृष्टा. तत्र टीका एव प्रमाणम्. धन्यवादः भगिनि, तदर्थमेव मम संशयः जातः. धन्यवादः.
I'm sorry, I didn't know I was on mute. So textbook is not uploaded. I will follow it up with the Vyoma team, and I will ensure that it is uploaded. Atra samapayamaha. Dhanyavadaha. Namaskaraha. Punaha shwaha milamaha. Dhanyavadaha.